अथ श्रीसूक्तम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदोम आवह। ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम्। अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवी जुषतां। कां सोऽस्मितां हिरण्यप्रकारार्मार्दां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं। चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः। उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूते स्मुराष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। क्षुप्तिपाशामलां ज्येष्ठा अलक्ष्मीं नासाम्यहम् अभूतिसमृद्धिं च सर्वां निर्णुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियं। मनसः कामनाकूतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः। कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिक्लितवस मे गृहे नीच देवीं मातरं श्रियं वासय मे कुले। आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदोम आवह। आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदोम आवह। ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभुतं गावो दास्योऽस्वान् विन्देयं पुरुषानहं। यः शुचि प्रयतो भूत्वा जुह्यादाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। पद्मानने पद्म उरु पद्माक्षी पद्मसम्भवे त्वं मा भजस्व पद्माक्षी येन सौख्यं लभाम्यहम्। अश्वदाये गोदाये धनदाये महाधने धनं मे जुषतां देवी सर्वकामाश्च देहि मे। पुत्रपौत्रधनं धान्यं हस्त्यस्वादिगवेरथं प्रजानां भवसि माता आयुष्मन्तं करोतु मां। धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्नुते। वैनतेय सोमं पीब सोमं पीबतु वृत्रहा सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः। न क्रोधो न च मात्सर्य न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सदा। वर्षन्तुं ते विभावरि दिवो अभ्रस्य विद्युतः रोहन्तु सर्वबीजान् यवब्रह्मा द्विषो जहि। पद्मप्रिये पद्मिनी पद्महस्ते पद्मालये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधस्त्व। या सा पद्मासनस्था विपुल कटितटी पद्मपत्रायताक्षी गम्भीरावर्तनाभिस्तनभर नमिता शुभ्रवत्रोत्तरीया। लक्ष्मीर्दिव्ये गजेन्द्रैर्मणिगण खचितैस्नापिता हेमकुम्भे नित्यं सा पद्महस्ता मम वसतु गृहे सर्वमङ्गल्ययुक्ता। लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपां कुरां। श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां। सिद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा। वराङ्कुशोपासमभीतिमुद्रां करैर्वहन्तीं कमलासनस्थां बालार्ककोटिं प्रतिभां त्रिनेत्रां भजेऽहमाद्यां जगदीश्वरीं त्वां। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तु ते। नारायणि नमोऽस्तु ते। नारायणि नमोऽस्तु ते। सरसिजनिलये सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यं। विष्णुपत्नी क्षमां देवीं माधवीं माधवप्रियां विष्णुः प्रियसखीं देवीं नमाम्यच्युतवल्लभां। महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। श्रीवर्चस्यमायुष्यमारोग्य मा विधात्पवमान्महीयते। धनं धान्यं पशुं बहुपुत्रलाभं सत्संवत्सरं दीर्घमायुः। ऋणरोगादिदारिद्र्य पापक्षुदपमृत्यवः भयशोकमनस्तापा नश्यन्तु मम सर्वदा। ॐ महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। ॐ शान्तिः शान्तिः शान्तिः। अथ श्री कनकधारास्तोत्रम्। अङ्गं हरेः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनैव मुकुलाभरणं तमालम्। अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायः। मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्रपा प्रणहितानि गतागतानि। मालार्दृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायः। विश्वामरेन्द्रपदविभ्रमदानदक्ष मानन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषीदतु मयि क्षणमेक्षणार्ध मिन्दीवरोदर सहोदरमिन्दिरायाः। आमीलिताक्षमधिगम्य मुदा मुकुन्द मानन्दकन्दमनिमेषमनङ्गतन्त्रम्। आकेकरस्थितकनीनिकपक्ष्मनेत्रं भूत्यै भवेन्मम भुजङ्गशयाङ्गनायः। बाह्यन्तरे मधुजितः श्रितकौस्तुभेया हारावलीव हरनीलमयी विभाति। कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायः। कालाम्बुदालिललितोरसिकैटभारेर्धाराधरे स्फुरति या तडितङ्गनेव मातुः समस्तजगतां महनीयमूर्तिर्भद्राणि मे दिशतु भार्गवनन्दनायः। प्राप्तं पदं प्रथमतः किल यत् प्रभावान् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतेत्तदिह मन्थरमेक्षणार्धं मन्दालसं च मकरालयकन्यकायाः। दद्यादयानुपवनो द्रविणाम्बुधारा मस्मिन्न किञ्चन विहङ्गशिशो विषण्ये दुष्कर्म धर्ममपनीय चिराय दूरं नारायण प्रणयिनी नयनाम्बुवाह। इष्टाविशिष्टमतयोऽपि ययार्दयार्द दृष्टा त्रिविष्टपदं सुलभं लभन्ते। दृष्टिप्रहिष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टरायः। गिरिदेवतेति गरुडध्वजसुन्दरीते शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिसुसंस्थितायै तस्मै नमस्त्रिभुवनैकगुरोत्तरुण्यै। श्रुत्यै नमस्तु शुभकर्मफलप्रसूत्यै रत्यै नमस्तु रमणीयगुणार्णवायै। शक्त्यै नमस्तु शतपत्रनिकेतनायै पुष्ट्यै नमस्तु पुरुषोत्तमवल्लभायै। नमोऽस्तु नालिकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूत्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै। सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये। यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसे स्त्वां मुरारिहृदयेश्वरीं भजे। सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यं। दिग्धस्थिभिः कनककुम्भमुखावसृष्ट सर्वाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं। कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम किञ्चनानां प्रथमं पात्रं कृत्रिमं दयायाः। स्तुवन्ति ये स्तुतिभिरमुभिरन्वं त्रयीमयीं त्रिभुवनमातरं रमां। गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः। अथ श्री इन्द्रकृत श्रीमहालक्ष्म्यष्टकम्। श्रीगणेशाय नमः। नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते। नमस्ते गरुडारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोऽस्तु ते। सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तु ते। सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोऽस्तु ते। आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी योगजे योगसम्भूते महालक्ष्मी नमोऽस्तु ते। स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे महापापहरे देवी महालक्ष्मी नमोऽस्तु ते। पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्मातर्महालक्ष्मी नमोऽस्तु ते। श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगस्थिते जगन्मातर्महालक्ष्मी नमोऽस्तु ते। महालक्ष्म्यष्टकस्तोत्रं यः पठे भक्तिमान् नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठे नित्यं महापापविनाशनं द्विकालं यः पठे नित्यं धनधान्यसमन्वितः त्रिकालं यः पठे नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवे नित्यं प्रसन्ना वरदा शुभा। अथ श्री महालक्ष्मीस्तोत्रम्। श्रीगणेशाय नमः। श्रीपराशर उवाच। सिंहासनगतः शक्रः सम्प्राप्य त्रिदिवं पुनः देवराज्ये स्थितो देवीं तुष्टावाब्जकरां ततः। इन्द्र उवाच। नमस्ते सर्वलोकानां जननी ममजसम्भवां श्रियमुन्निद्रपद्माक्षीं विष्णुवक्षस्थलस्थितां पद्मालयां पद्मकरां पद्मपत्रनिभेक्षणां वन्दे पद्ममुखीं देवीं पद्मनाभप्रियाम्यहं। त्वं सिद्धिस्त्वं स्वधा स्वाहा सुधा त्वं लोकपावनी सन्ध्या रात्रिः प्रभाभूतिर्मेधा श्रद्धा सरस्वती यज्ञविद्या महाविद्या गुह्यविद्या च शोभने आत्मविद्या च देवी त्वं विमुक्तिफलदायिनी। आन्वीक्षिकी त्रयी वार्ता दण्डनीतिस्त्वमेव च सौम्या सौम्यैर्जगद्रूपे त्वयैतद्देवि पूरितं। का त्वन्या त्वमृते देवी सर्वयज्ञमयं वपुः आध्यास्ते देवदेवस्य योगचिन्त्यं गदाभृतः। त्वया देवी परित्यक्तं सकलं भुवनत्रयं विनष्टप्रायमभवत्व येदानीं समेधितं। दाराः पुत्रास्तथागारं सुहृद्धान्यधनादिकं भवत्येतन्महाभागे नित्यं तद्वीक्षणानृणां। शरीरारोग्यमैश्वर्यमरिपक्षक्षयः सुखं देवी त्वदृष्टिदृष्टानां पुरुषाणां न दुर्लभं। त्वमम्बा सर्वभूतानां देवदेवो हरिः पिता त्वयैतद्विष्णुना चाम्ब जगद्व्याप्तं चराचरं। मनः कोशस्तथा गोष्ठं मा गृहं मा परिच्छदं मा शरीरं कलत्रं च त्यजेथः सर्वपावनी। मा पुत्रान् मा सुहृद्वर्गा मा पशूनां विभूषणं त्यजेथा मम देवस्य विष्णुर्वक्षस्थलाश्रये। सत्त्वेन सत्यशौचाभ्यां तथा शीलादिभिर्गुणैः त्यजन्ते ते नरा सद्यः सत्यक्ता ये त्वया मले। त्वयावलोकितः सद्यः शीलाद्यैरखिलैर्गुणैः कुलैश्वर्यश्च पूज्यन्ते पुरुषाः निर्गुणा अपि। सश्लाघ्यः स गुणे धन्यः स कुलीनः स बुद्धिमान् स सुरः स च विक्रान्तो यस्त्वया देवि वीक्षितः। सद्यो वैगुण्यमायान्ति शिलाद्याः सकला गुणाः पराङ्मुखी जगद्धात्रे यस्य त्वं विष्णुवल्लभे। न ते वर्णयितुं शक्ता गुणान् जिह्वापि देधसे। प्रसीद देवि पद्माक्षि मास्मां त्याक्षिः कदाचनः। श्रीपराशर उवाच। एवं श्रीः संस्तुता सम्यक् प्राह हृष्टा शतक्रतुं शृण्वन्ता सर्वदेवानां सर्वभूतस्थिता द्विज। श्रीरुवाच। परितुष्टास्मि देवेश स्तोत्रेणानेन ते हरेः। वरं वृणीष्व यस्त्विष्टो वरदाहं तवागता। इन्द्र उवाच। वरदा यदि मे देवी वरार्हो यदि वाप्यहं त्रैलोक्यं न त्वया त्याज्य एष मेस्तु वरः परः। स्तोत्रेण यस्तवैतेन त्वां स्तोष्यस्तब्धिसम्भवे स त्वया न परित्याज्यो द्वितीयोऽस्तु वरो मम। श्रीरुवाच। त्रैलोक्यं त्रिदशः श्रेष्ठ न सत्यक्षामि वासव। दत्तो वरो मयायं ते स्तोत्राराधनतुष्ट्या यश्च सायं तथा प्रातः स्तोत्रेणानेन मानवः स्तोष्यते चेन्न तस्याहं भविष्यामि पराङ्मुखी। श्रीपराशर उवाच। एवं वरं ददो देवी देवराजाय वै पुरा मैत्रेय श्रीर्महाभागा स्तोत्राराधनतोषिता भृगोख्यातां समुत्पन्ना श्रीः पूर्वमुदधेः पुनः देवदानवयत्नेन प्रसूतामृतमन्थने। एवं यदा जगत्स्वामी देवराजो जनार्दनः अवतारः करोत्येषा तदा श्रीस्तस्य हायिनी पुनश्च पद्मा सम्भूता यदादित्यो भवद्धरिः यदा च भार्गवो रामस्तदा भूद्धरणित्विजं राघवत्वे भवत्सीता रुक्मिणी कृष्णजन्मनि। अन्येषु चावतारेषु विष्णुरेखानपायिनी देवत्वे देवदेहेयं मानुषत्वे च मानुषी विष्णुर्देहानुरूपां वै करोत्येषात्मनस्तनुं। यश्चैत शृणुया जन्म लक्ष्म्या पञ्च पठेन्नरः श्रियो न विच्युतिस्तस्य गृहे यावत्कुलत्रयं पठ्यते येषु चैवर्षे गृहेषु श्रीस्तवं मुने। अलक्ष्मीः कलहाधारा न ते स्वास्ते कदाचनः। एतत्ते कथितं ब्रह्मन् यन्मा त्वं परिपृच्छसि। क्षीराब्धोऽसिर्यथा जाता पूर्वं भृगुसुता सती। इति श्री विष्णुपुराणे महालक्ष्मीस्तोत्रं सम्पूर्णम्। अथ श्री विष्णुसहस्रनाम स्तोत्रम्। हरिः ॐ। श्री परमात्मने नमः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। ॐ अथ सकल सौभाग्यदायकं श्री विष्णु सहस्रनाम स्तोत्रम्। हरिः ॐ। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। यस्य द्विरद्वस्त्राद्यः पारिषद्यः परः सतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं त्रमाश्रये। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रकल्मषं पराशरात्मजं वन्दे। शुकतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे। यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्तभूतानां आदिभूताय भूवृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। श्रीवैशम्पायन उवाच। श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच। किमेकं दैवतं लोके किं व्यापेकं परायणं स्तुवन्तः कं कमर्चन्तः प्राप्नुयुर्मानवः शुभं। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। भीष्म उवाच। जगत्प्रभुं देवदेव अनन्तं पुरुषोत्तमं स्तुवन्तं नाम सहस्रेण पुरुषः सततोत्थितः। त्वमेव चार्चयन्नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन् नमस्यंश्च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखातिको भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चेन्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं दैवतानां च भूतानां यो व्ययः पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णुर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोऽनुष्टुप् तथा देवो भगवान् देवकीसुतः। अमृतांशुद्भवो बीजं शक्तिर्देवकीनन्दनः त्रिमासा हृदयं तस्य स्यान्तर्थे विनियोज्यते। विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम्। श्रीवेदव्यास उवाच। ॐ अस्य श्रीविष्णुदिव्यसहस्रनाम स्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः श्रीमहाविष्णु परमात्मा श्रीमन्नारायणो देवता अमृतांशुद्भवो भानुरिति बीजं देवकीनन्दनः स्रष्टेति शक्तिः उद्भवः क्षोभणो देव इति परमो मन्त्रः। शङ्खभृन्नन्दकी चक्रिति किलकं सारङ्गधन्वा गदाधर इत्यस्त्रं रथाङ्गपाणि रक्षोभ्य इति नेत्रं त्रिसामासामगः सामेति कवचम् आनन्दं परं ब्रह्मेति योनिः ऋतिः सुदर्शनः काल इति दिग्बन्धः श्रीविष्णुरूप इति ध्यानं। श्रीमहाविष्णुप्रीत्यर्थे सहस्रनाम स्तोत्रपाठे विनियोगः। अथ ध्यानम्। ॐ नमो वासुदेवाय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पितकौशिवेयवासं श्रीवत्साङ्गं कौस्तिभोभासिताङ्गं पुण्यपेतं पुण्डरीकायताक्षं विष्णु वन्दे सर्वलोकैकनाथं। नमः समस्तभूतानामादिभूताय भूवृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। शङ्खचक्रं सकिरीटिकुण्डलं सपीतवस्त्रं सरिसूरिहेक्षणं सहारवक्षस्थलकौस्तुभस्त्रियं नमामि विष्णुं शिरसा चतुर्भुजं। छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्याम मायताक्षमलंकृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रयेत्। अथ स्तोत्रम्। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्य भवत्प्रभुः। भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः। भूतात्मा परमात्मा च मुक्तानां परमागतिः। अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च। योगो योगविदां नेता प्रधानपुरुषेश्वरः। नारसिंह वपुः श्रीमान् केशवः पुरुषोत्तमः। सर्वः सर्वः शिवः स्थाणुर्भूतादिर्निधिरव्ययः। सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः। स्वयंभुः शम्भुरादित्यः पुष्कराक्षो महास्वनः। अनादिनिधिनो धाता विधाता धातुरुत्तमः। अप्रमेयो हृषीकेशः पद्मनाभो मरप्रभुः। विश्वकर्मा मनुस्त्वष्टा स्थविष्ठस्थविरो ध्रुवः। अग्राह्य शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः। प्रभुतस्त्रिककुब्धाम पवित्रं मङ्गलं परम्। ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः। हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः। ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः। अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान्। सुरेशः शरणं शर्म विश्वरेतः प्रजाभवः। अह संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः। अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वाधिरच्युतः। वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः। वसुर्वसुमनः सत्यः समात्मा सम्मितः समः। अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः शुचिस्रवः। अमृतः शाश्वतस्थाणुर्वारारोहो महातपः। सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः। वेदो वेदविद्व्यङ्गो वेदाङ्गो वेदवित्कविः। लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः। चतुरात्मा चतुर्व्यूहश्चतुर्दंष्ट्र चतुर्भुजः। भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः। अनघो विजयो जेता विश्वयोनिः पुनर्वसुः। उपेन्द्रो वामनः प्रांशुरमोघः शुचिरुर्जितः। अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः। वेद्यो वेदः सदा योगी वीरः माधवो मधुः। अतीन्द्रियो महामायो महोत्साहो महाबलः। महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः। अनिर्देश्यः वपुः श्रीमान् हेयात्मा महादृघृक। महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः। अनिरुद्धः सुरानन्दो गोविन्दो गोविदापतिः। मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः। हिरण्यनाभः सुतपा पद्मनाभः प्रजापतिः। अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः। अजो दुर्मर्षणः शास्ता विस्तृतात्मा सुरारिहा। गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः। निमिषो निमिषः वाचस्पतिरुदारधिः। अग्रणीर्ग्रामणिः श्रीमान् न्यायो नेता समीरणः। सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात्। आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः। अहः संवर्तको वह्निरनिलो धरणीधरः। सुप्रसादः प्रसन्नात्मा विश्वदृग्विश्वभुग्विभुः। सत्कर्ता सत्कृतः साधुर्जह्नु नारायणो नरः। असंख्ययो प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः। सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः। वृषाही वृषभो विष्णुर्वृषपर्वा वृषोदरः। वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः। सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः। नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः। ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः। श्रद्धस्पष्टाक्षरो मन्त्रश्चन्द्रासुर्भास्करद्युतिः। अमृतांशुद्भवो भानुः शशविन्दुः सुरेश्वरः। औषधं जगतः सेतु सत्यधर्मपराक्रमः। भूतभव्यभवन्नाथः पवनः पावनो नलः। कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः। युगदादिकृद्युगावर्तो नैकमायो महासनः। अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्दजित। इष्टो विशिष्टशिष्टेष्टः शिखण्डी नहुषो वृषः। क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः। अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः। अपानिधिरधिष्ठान अप्रमत्तः प्रतिष्ठितः। स्कन्धः स्कन्धधरो दुर्यो वरदो वायुवाहनः। वासुदेवो बृहद्भानुर्आदिदेवः पुरन्दरः। अशोकशास्तरणस्तारः सुरः शौरीर्जनेश्वरः। अनुकूलः सतावर्तः पद्मी पद्मनिभीक्षणः। पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत। महर्धिरिग्धो वृद्धात्मा महाक्षो गरुडध्वजः। अतुलः शरणो भीमः समयज्ञो हविर्हरिः। सर्वलक्षणलक्षण्यो लक्ष्मीमान् समितिञ्जयः। विक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः। महीधरो महाभागो वेगवानमितासनः। उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः। करणं कारणं कर्ता विकर्ता गहनो गुहः। व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः। परधिः परमस्पष्ट तुष्टः पुष्टः सुवेक्षणः। रामो विरामो विरजो मार्गो नेयो नयो नयः। विरह शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः। वैकुण्ठः पुरुषः प्राणः प्राणदः प्राणवः पृथुः। हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरथोच्छजः। ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः। उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः। विस्तारः स्थावरस्थारुः प्रमाणं बीजमव्ययम्। अर्थोऽनर्थो महाकोशो महाभोगो महाधनः। अनिर्वीर्णः स्थविष्ठोर्भुर्धर्मयूपो महामखः। नक्षत्रनेमिर्नक्षत्रे क्षमः क्षामः समीहनः। यज्ञ इज्यो महेज्यश्च क्रतुः सत्रं सतां गतिः। सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम्। सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत्। मनोहरो जितक्रोधो वीरबाहुर्विदारणः। स्वापनः स्ववसो व्यापी नैकात्मा नैककर्मकृत। वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः। धर्मगुब्धर्मकृद्धर्मे सदसच्छरमक्षरम्। अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः। गभस्थनेमिः स्वक्तस्थः सिंहो भूतमहेश्वरः। आदिदेवो महादेवो देवेशो देवभृग्गुरुः। उत्तरो गोपितिर्गोप्ता ज्ञानगम्यः पुरातनः। शशिरभूतभृग्भोक्ता कपीन्द्रो भूरिदक्षिणः। सोमपोऽमृतपः सोमः पुरुजित्पुरुषोत्तमः। विनयो जयः सत्यसन्धो दशार्षः स्वात्वतां पतिः। जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः। अम्भो निधिरनन्तात्मा महोदधिशयोऽन्तकः। अजो महार्हः स्वाभाव्यो जितामित्रः प्रमोदनः। आनन्दो नन्दनो नन्दः सत्यधर्मातिविक्रमः। महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः। त्रिपदस्त्रिर्दशाध्यक्षो महाशृङ्गः कृतान्तकृत। महावराहो गोविन्दः सुषेणः कनकाङ्गदी। गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः। वेधः स्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः। वरुणो वारुणो वृक्षः पुष्कराक्षो महामनः। भगवान् भगहानन्दी वनमाली हलायुधः। आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः। सुधन्वा खण्डपरशुर्दारुणो द्रविणप्रदः। दिवस्पृकः सर्वव्यासो वाचस्पतिरयोनिजः। त्रिसामा सामगः साम निर्वाणं भेषजं विषः। सन्न्यासकृच्छमः शान्तो निष्ठः शान्तिः परायणं। शुभाङ्गः शान्तिदः सृष्टा कुमुदः कुवलेशयः। गोहितो गोपतिर्गोप्ता। वृषभाक्षो वृषप्रियः। अनिर्वर्ती निवृत्तात्मा संक्षिप्ताक्षेमकृच्छिवः। श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमताम्बरः। श्रीदः श्रीसः श्रीनिवासः श्रीनिधिः श्रीविभावनः। श्रीधरः श्रीकरः श्रेयः श्रीमाङ्लोकत्रयाश्रयः। स्वच्छः स्वङ्गः सतानन्दो नन्दिर्ज्योतिर्गणेश्वरः। विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्न संशयः। उदीर्णः सर्वतश्चूर निशः शाश्वतस्थिरः। भूषयो भूषणो भूतिर्विशोकः शोकनाशनः। अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः। अनिरुद्धो प्रतिरथः प्रद्युम्नोमितविक्रमः। कालनेमि निहावीरः सौरिः सुरजनेश्वरः। त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः। कामदेवः कामपालः कामी कान्तः कृतागमः। अनिर्देश्य वपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः। ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्म विवर्धनः। ब्रह्मविद्ब्राह्मणो ब्राह्मी ब्रह्मज्ञो ब्राह्मणप्रियः। महाक्रमो महाकर्मा महातेजा महोरगः। महाक्रतुर्महायज्वा महायज्ञो महाहविः। स्तव्यस्तवप्रियः स्तोत्रं स्तुतिस्तोतारणप्रियः। पूर्णः पूरयिता पूर्णः पुण्यकीर्तिरनामयः। मनोजवस्तीर्थकरो वसुरेता वसुप्रदः। वसुप्रदो वासुदेवो वसुर्वसुमना हविः। सग्धिः सत्कृतिः सत्ता सद्भुतिः सत्परायणः। सुरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः। भूतावासो वासुदेवः सर्वासु निलयो नलः। दर्पहा दर्पदो दृप्तो दुर्धरोथापराजितः। विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान्। अनेकमूर्तिरव्यक्तः शतमूर्तिशताननः। एकोनैकः सवः कः किं यत्तत्पदनुत्तमम्। लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः। सुवर्णवर्णो हेमाङ्गो वाराङ्गश्चन्दनाङ्गदी। वीरहा विषमः शून्यो घृताशीरचलश्चलः। अमानी मानदो मान्यो लोकस्वामी त्रिलोकघृक। सुमेधा मेधजो धन्यः सत्यमेधाधराधरः। तेजो वृषोद्युतिधरः सर्वसत्रभृताम्बरः। प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः। चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः। चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात्। समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः। दुर्लभो दुर्गमो दुर्गो दूरावासो दुरारिहा। शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः। इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः। उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः। अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी। सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः। महानदो महागर्तो महाभूतो महानिधिः। कुमुदः कुन्दरः कुन्दः पर्जन्यपावनोऽनिलः। अमृतासोऽमृतवपुः सर्वज्ञः सर्वतोमुखः। सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः। न्यग्रोधोदुम्बरो स्वस्थ्यश्चारुरान्ध्रनिषूदनः। सहस्रार्चिर्सप्तजिह्वः सप्तैधाः सप्तवाहनः। अमूर्तिरनघोचिन्त्यो भयकृद्भयनाशनः। अणुर्बृहत्कृशः स्थूलो गुणभृन्निर्गुणो महान्। अधृतः स्वधृतः स्वास्य प्राग्वंशो वंशवर्धनः। भारकृत्कथितो योगी योगी सः सर्वकामदः। आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः। धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः। अपराजितः सर्वसहो नियन्ता नियमो यमः। सत्त्वान् सात्विकः सत्यः सत्यधर्मपरायणः। अभिप्रायः प्रियार्होर्हः प्रियकृतप्रीतिवर्धनः। विहाय स गतिर्ज्योतिः सुरुचिर्हूतभुग्विभुः। रविर्विरोचनः सूर्यः सविता रविलोचनः। अनन्तो हूतभुग्भोक्ता सुखदो नैकजोऽग्रजः। अनिर्विर्णः सदामर्षि लोकाधिष्ठानमद्भुतः। सनात् सनातनतमः कपिलः कपिरव्ययः। स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिर्भुक् स्वस्ति दक्षिणः। अरौद्रः कुण्डली चक्रे विक्रम्युर्जितशासनः। शब्दातिगः शब्दसहः शिशिरः सर्वरीकरः। अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणान्वरः। विद्वत्त्वमो वीतभयः पुण्यश्रवणकीर्तनः। उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः। वीरहारक्षणः सन्तो जीवन्तः पर्यवस्थितः। अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापहः। चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः। अनादिर्भुर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः। भीमो भीमपराक्रमः। आधारनीलयो धाता पुष्पहासः प्रजागरः। ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणः। प्रमाणं प्राणनिलयः प्राणभृत्प्राणजीवनः। तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः। भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः। यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः। यज्ञभृत् यज्ञकृत् यज्ञे यज्ञभुग् यज्ञसाधनः। यज्ञान्तकृत् यज्ञगुह्य मन्नमन्नाद एव च। आत्मयोनिः स्वयज्जातो वैखानः सामगायनः। देवकीनन्दनः स्रष्टा क्षितिशः पापनाशनः। शङ्खभृक्नन्दकी चक्रे सारङ्गधन्वा गदाधरः। रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः। सर्वप्रहणयायुधः ॐ नमः इति। वनमाली गदी सार्ङ्गी शङ्खी चक्री च नन्दकी। श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतो। श्रीवासुदेवोऽभिरक्षतो। ॐ नमः इति। भीष्म उवाच। इतिदं कीर्तनीयस्य केशवस्य महात्मनः नाम्ना सहस्रं दिव्यानामशेषेण प्रकीर्तितं। य इदं शृणुया नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः। वेदान्तगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत्। वैश्यो धनसमृद्धः स्याक्षु क्षुद्रः सुखमवाप्नुयात्। धर्मार्थी प्राप्नुयात् धर्म अर्थार्थी चार्थमाप्नुयात्। कामानवाप्नुयात् कामे प्रजार्थी प्राप्नुयात् प्रजाम्। भक्तिमान् यः सदोत्थाय शुचिस्तद्गतमानसः। सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तये। यः प्राप्नोति विपुलं ज्ञातिप्राधान्यमेव च। अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यमुत्तमम्। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। भवत्यरोगो द्युतिमान् बलरूपगुणान्वितः। रोगार्तो मुच्यते रोगात् वधो मुच्येत बन्धनात्। भयामुच्येत भीतस्तु मुच्येतापन्न आपदः। दुर्गाण्यतीतरात्यासु पुरुषः पुरुषोत्तमं स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः। वासुदेवाश्रयो मार्त्यो वासुदेवपरायणः। सर्वपापविशुद्धात्मा यति ब्रह्म सनातनं। न वासुदेव भक्तानां न शुभं विद्यते क्वचित्। जन्म मृत्योर्जरा व्याधि भयं नैवोपजायते। इमं स्तवमधीयानः श्रद्धा भक्तिसमन्वितः। युज्यतात्मसुखशान्ति श्रीधृति स्मृतिकीर्तिभिः। न क्रोधो न च मात्सर्य न लोभो नाशुभामतिः। भवन्ति कृतपुण्यानां। भक्तानां पुरुषोत्तमे। द्योसचन्द्रार्कनक्षत्रा हन्दिशो भूर्महोदधिः वासुदेवस्य वीर्येण विधृतानि महात्मना। ससुरासुरगन्धर्वं सयछोरगराक्षसं जगद्वशे वर्तते त्वं कृष्णस्य सचराचरम्। इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजो बलं धृतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च। सर्वागमानामाचारः प्रथमं परिकल्पयेत् आचारः प्रभवो धर्मो धर्मस्य प्रभुरच्युतः। ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमाजङ्गमं चेदं जगन्नारायणोद्भवं। योगो ज्ञानं तथा साङ्ख्यं विद्यः शिल्पादिकर्म च वेदः शास्त्राणि विज्ञानमेतत् सर्वं जनार्दनात्। एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रिलोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुगव्ययः। इमं स्तवं भगवतो विष्णुर्व्यासेन कीर्तमा पठेद्य इच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च। विश्वेशर्मजं देवं जगतः प्रभुमव्ययं भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवं, न ते यान्ति पराभवम्। ॐ नमः इति। अर्जुन उवाच। पद्मपत्रविशालाक्ष पद्मनाभ सुरोत्तम भक्तानामनुरक्तानां त्राता भव जनार्दन। श्रीभगवानुवाच। यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशयः, स्तुत एव न संशयः। ॐ नमः इति। व्यास उवाच। वासनाद्वासुदेवस्य वासितं भुवनत्रयं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते। श्रीवासुदेव नमोऽस्तु। ॐ नमः इति। पार्वत्युवाच। केनोपायेन लघुनां विष्णुर्नाम सहस्रकं पठ्यते पण्डितैर्नित्यं श्रोतुमिच्छाम्यहं प्रभो। ईश्वर उवाच। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम नाम वरानन। ॐ नमः इति। ब्रह्मोवाच। नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। सहस्रकोटियुगधारिणे नमः। ॐ नमः इति। सञ्जय उवाच। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविर्जयो भूतिर्ध्रुवा नितिर्मतिर्मम। श्रीभगवानुवाच। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहं। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। आर्ता विशष्णाः शिथिलाश्च भीता घोरेषु च व्याधिवर्तमानः सङ्कीर्त्य नारायण शब्दमात्रं विमुक्तदुःखा सुखिनो भवन्ति। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। इति श्री विष्णु दिव्य सहस्रनाम स्तोत्रं सम्पूर्णम्।